यही अद्य वयम् आचार्य द्वितीयवर्षस्य व्याकरणविषये प्रथमपत्रम् आरभामहे। अस्मिन् हि पत्रे लघुशब्देन्दुशेखरस्य अजन्तुपुल्लिङ्गादारभ्य अभ्यन्तं यावत् पाठ्यक्रमे निर्धारितो वर्तते एषः ग्रन्थः। भवन्तः जानन्ति एव यत् प्रातिपदिकसंज्ञायाः सूत्रद्वयं वर्तते। अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्येकं, कृत्तद्धितसमासाश्च इति द्वितीयम्। स्वादिविधानं कस्मात् भवेत् इति जिज्ञासायां प्रातिपदिकसंज्ञादेव स्वादिविधानं जायते। अतः स्वादिप्रत्ययानां विधानात् प्राक् प्रातिपदिकसंज्ञायाः ज्ञानम् आवश्यकम् इति मत्वा प्रथमं प्रातिपदिकसंज्ञायाः सूत्रम् अत्र उपस्थापितम्। अस्मिन् सूत्रे अर्थवत् इत्येकं पदम्, अधातु इति द्वितीयं पदम्, अप्रत्ययः इति तृतीयं पदम्, प्रातिपदिकम् इति चतुर्थं पदं वर्तते। प्रत्येकं पदस्य अर्थं यावत् सम्यक्तया नावगम्यते तदा समग्रस्य सूत्रस्य अर्थम् अवगन्तुं न शक्नुयात् इति बुद्ध्या प्रत्येकं पदस्य अर्थविवेचनं प्रस्तूयते। तत्र अर्थवत् पदस्य विग्रहः अस्ति, अर्थः अस्ति अस्य इति अर्थवत्। एवं अधातु इत्यत्र न धातु अधातु, अत्र पर्युदासः वर्तते। नयः भेदद्वयं भवति, पर्युदासः प्रसह्यप्रच्छेदश्च। तत्र यदि प्रसह्यप्रच्छेदः क्रियते चेत् तदा तस्य नयः क्रिया सह सम्बन्धो भवति। अतः क्रियायाः अध्यारः कर्तुं शक्यते। वाक्यभेदः भविष्यति। असमर्थसमासस्य कल्पना कर्तव्या भविष्यति। एतत् सर्वं मनसि निधाय अत्र प्रसह्यप्रच्छेदं परित्यज्य पर्युदासः एव स्वीकृतः वर्तते। यः पर्युदासः भवति सः सदृशग्राही भवति, तद्भिन्न तत्सदृशार्थको भवति। अतः धातुभिन्नः धातुसदृशः कश्चन शब्दः इति अधातुपदस्य अर्थः भवति। एवमेव अप्रत्यय इत्यत्रापि तथैव पर्युदासः वर्तते। तेन प्रत्ययभिन्नः प्रत्ययसदृशः कश्चन शब्दः भवेदिति। अत्र हि अप्रत्ययान्तपदस्य आवृत्तिः क्रियते। एवं प्रत्ययग्रहणपरिभाषया प्रत्ययग्रहणे तदन्ताग्राह्या इति परिभाषया तदन्तस्य लाभः भवति।
तेन आवृत्तस्य अप्रत्ययस्य यत् अप्रत्यन्तम् अर्थः अस्माभिः गृहीतः तस्य प्रत्यन्तभिन्नं प्रत्यन्तसदृशम् इत्यर्थः अवगम्यते। इत्थञ्च समग्रस्य सूत्रस्य अर्थः भवति धातुभिन्नं प्रत्ययभिन्नं प्रत्यन्तभिन्नं अर्थवत् शब्दस्वरूपं यत् तत् प्रातिपदिक संज्ञां लभते इति। एतत् सर्वं मनसि निधाय श्रीमता भट्टोजी दीक्षितेन सिद्धान्तकौमुद्याः मूले उक्तं धातुं प्रत्ययं प्रत्यञ्च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञं स्यादिति। भवन्तः जानन्ति एव यत् लघुशब्देन्दुशेखरोऽपि वैयाकरणसिद्धान्तकौमुद्याः एव व्याख्याग्रन्थः वर्तते। अतः सिद्धान्तकौमुद्यां श्रीमता भट्टोजी दीक्षितेन यदुक्तं तस्य व्याख्यानम् अत्र श्रीमता नागेशभट्टेन स्वकीये लघुशब्देन्दुशेखरे क्रियते। तथैव तत्र लिखितं यत् स्वादिविधौ प्रातिपदिक संज्ञायाः अधिकारः अस्ति, अतः तां संज्ञां ज्ञातुमः अर्थवदिति। अत्र पुनः जिज्ञासा क्रियते यत् प्रत्यग्रहणपरिभाषया यत् तदन्तस्य यद् ग्रहणं जातम् आवृत्ते अप्रत्ययग्रहणे तत्र तदन्तवेदिपरिभाषया यत् अप्रत्यन्तम् अर्थात प्रत्यन्तभिन्नत्वं गृहीतं तत् कुतः इति। यतोहि एका अन्यापि परिभाषा वर्तते संज्ञाविधौ तदन्तग्रहणं नास्ति इति। अर्थात यत्र संज्ञायाः विधानं भवति तत्र प्रत्ययेन तदन्तस्य उपस्थितिर्न भवति। यहापि प्रातिपदिक संज्ञायाः विधानं वर्तते, अतः प्रत्ययेन प्रत्यन्तस्य लाभः कुतः स्यादिति। तत्र समाधानं दीयते यत् संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषायाः प्रवृत्ति तत्रैव भवति यत्र साक्षात् कमपि प्रत्ययम् उद्दिश्य काचित् संज्ञा विधीयते तत्रैव यथा तत्वतु निष्ठा इति सूत्रेण साक्षात् तत्वतु प्रत्ययो उद्दिश्य निष्ठा संज्ञा विधीयते। अतः तत्र तदन्तस्य उपस्थितिः भवितुं नार्हति। तेन तत्वतु एतत् अनुपूर्वी प्रत्ययस्यैव निष्ठा संज्ञा विधीयते, न तु तत्त्वतस्य निष्ठा संज्ञा भवति। एवमेव तरप् तम्पुघा इत्यत्र साक्षात् तमप्रत्ययम् उद्दिश्य घ संज्ञा विधीयते। अतः केवलस्य तरप्रत्ययस्य केवलस्य तमप्रत्ययस्य घ संज्ञा भवति, तरवन्तस्य तमवन्तस्य घ संज्ञा न भवति। परञ्च अत्र हि सूत्रे कमपि तादृशं प्रत्ययम् उद्दिश्य प्रातिपदिक संज्ञा नैव विधीयते। अतः तस्याः परिभाषायाः अयं विषयः नास्ति। अतः संज्ञाविधौ तदन्तग्रहणं नास्ति इति परिभाषायाः अत्र प्रवृत्तिर्न भवति इति। अतएव मूले लिखितं संज्ञाविधौ इति निषेधस्तु प्रत्ययस्य यत्र संज्ञा तद्विषये इति भावः। अर्थात प्रत्ययस्य यत्र संज्ञा विधीयते तत्रैव तस्याः परिभाषायाः प्रवृत्तिर्भवति। अर्थात साक्षात् प्रत्ययनिष्ठ उद्देश्यता के उद्देश्यता निरूपित प्रत्यय विधौ एवं तस्याः परिभाषायाः प्रवृत्तिर्भवति। यह तद्विषयः नास्ति, अतः तस्याः परिभाषायाः प्रवृत्तिर्भवितुं नार्हति।
श्रीमता नागेशभट्टेन अर्थवत्वम् अत्र परिष्कृतं। यद्यपि प्रौढमनोरमा ग्रन्थे अर्थवत् इत्यस्य वृत्तिमत्वम् अर्थवत्वम् इति स्वीकृतं, पुनश्च अनुवृत्तस्य अर्थवत् पदस्य उत्तरस्मिन् कृतद्धित समासाश्च इति सूत्रे तत्र एकाकी भावेन लौकिके प्रयोगे प्रसिद्धत्वम् अर्थवत्वम् अङ्गीकृतं। तत्र जिज्ञासा भवति यत् एकस्यैव अर्थवत् पदस्य प्रथमे सूत्रे अन्यः अर्थः, द्वितीये सूत्रे च अन्यः अर्थः क्रियते। एतत्तु गौरवाय नयि गोधा सर्पन्ति सर्पणाचाहिर्भवतीति। अतः अर्थवत् पदस्य तादृशः कश्चन विशिष्टः अर्थः अस्माभिः स्वीकर्तव्यः, येन उभयत्र सूत्रे तस्य संगतिः स्यात्। एतत् सर्वं मनसि आधाय श्रीमता नागेशभट्टेन अत्र अर्थवत्वं परिष्कृतं। तद्धि एतत् संज्ञाफलभूत विभक्तितर समभिव्याहारानपेक्षया लोक्यर्थविषय बोधजनकत्वम् अर्थवत्वमिति। भवन्तः अपि एनं परिष्कारं नूनं अधिगच्छन्तु। एतत् संज्ञाफलभूत विभक्तितर समभिव्याहारानपेक्षया लोक्यर्थविषयं बोधजनकत्वम् अर्थवत्वमिति। अस्य लक्षणस्य संगतिश्चेत्थम्। अत्र एतत् संज्ञा अत्र षष्ठी तत्पुरुषः समासः ग्राह्य। एतस्य संज्ञा एतत् संज्ञा एतत् पदेन हि यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत्पदं ग्राह्यं तेन रामादेः एतत् पदेन ग्रहणं तेन एतस्य संज्ञा रामादेः संज्ञा। या संज्ञा चिकीर्षिता प्रातिपदिक संज्ञा तत्फलभूता विभक्ति स्वादि विभक्ति तद इतरः घटपटादि तत्समभिव्याहारः अर्थात घटपट पद समीपोच्चरित अपेक्ष अनभि समा तत्समभिव्याहारस्य अनपेक्षया समीप घटपट पदस्य राम पदस्य समीपे उच्चारणं विनापि यदि लोके अर्थबोधजनकता अस्ति चेत् तदा तत्र अर्थवत्वं ग्रहीतुं शक्यते। एथञ्च रामशब्दस्य समीपे यदि घटपटादिपदानाम् उच्चारणं नापि क्रियते तथापि रामपदेन दशरथस्य अपत्यरूपः अर्थः बुध्यते। अतः रामे दशरथापत्यरूप अर्थबोधजनकत्वात् रामपदस्य प्रातिपदिक संज्ञा भवितुम् अर्हति। अत्र यदि एषा चासौ संज्ञा एतत् संज्ञा कर्मधार स्वीक्रियते तदा एतत् संज्ञेन एतत् पदेन तत्र प्रातिपदिक संज्ञा एव ग्रहणं भवितुम् अर्हति, तेन दोषः स्यात्। अतएव अत्र षष्ठी तत्पुरुषः एव समासः स्वीकृतो भवति। एतस्य संज्ञा एतत् संज्ञा इति। यदि एतादृशं विशिष्टम् अर्थवत्वम् अस्माभिः न गृह्येत तदा सामान्यतया यदि अर्थवत्वस्य लाभः स्यात् तत्तु पर्युदासबलेनैव ग्रहीतुं शक्येत। अतएव मूले लिखितम् अस्ति अन्यथा अधातुरिति पर्युदासेन व्याख्यानात् अर्थवत्वेनैव सादृश्य ग्रहणेन सिद्धे उत्तर सूत्रे कृतानीनाम् अनर्थकानाम् अप्रसिद्धेस्तद्वैयर्थ्यं स्यात्। यदि एतादृशं विशिष्टम् अर्थवत्वं न गृह्येत तदा अधातु इत्यत्र पर्युदासबलेन
धातुसदृशः धातु भिन्नः यः अर्थः तत्र व्याख्यानेन सादृश्यञ्च अर्थवत्वेन इत्यनेन ग्रहणेन अर्थवत्वस्य लाभः स्यादेव। पुनः सूत्रे अर्थवद्ग्रहणस्य वैयर्थ्यं स्यात्। अतः सूत्रे यत् अर्थवत् ग्रहणं कृतमस्ति तेन कश्चन विशिष्ट अर्थः गृह्यते। तेन कृत्पदेन उत्तरसूत्रे कृतद्धिसमासाश्च इत्यत्र कृत्पदेन यः शास्त्रीयः अर्थः तद्धित्पदेन यः शास्त्रीयः अर्थः स न गृह्यते, अपितु लोके प्रसिद्धः यः अर्थः स एव अर्थः गृह्येत। तदेव मूले लिखितम् उत्तरसूत्रे कृदादीनाम् अनर्थकानाम् अप्रसिद्धे। कृदादीनाम् अनर्थकानाम् अर्थात शास्त्रे यद्यपि तस्य सार्थकता अस्ति परञ्च लोके तस्य नैरर्थक्यमेव अस्ति। लोके अण् इत्यनेन अपत्यस्य अर्थस्य बोधः न जायते। इत्थञ्च लोके अणपदस्य कर्तृत्वरूपस्य अर्थस्य बोधः न जायते। लोके तु कृदन्त प्रयोगेनैव अपत्यार्थस्य अर्थस्य बोधः जायते। यथा औपगमः इत्यत्र अणन्तेन औपगमशब्देन उपगोरपत्यम् इति अर्थस्य लाभः जायते। लोके अणप्रत्ययेन कर्तु अर्थस्य बोधः न जायते, अपितु कुम्भं करोति कुम्भकारः इत्यत्र अणन्तेनैव लोके कर्तृ अर्थस्य लाभः जायते इति। अतः विशिष्ट अर्थवत्वबोधनाय नागेशभट्टेन एतत् संज्ञा फलभूत विभक्तितर समभिव्याहारानपेक्षया लोकेर्थविषयकबोधजनकत्वम् अर्थवत्वं स्वीकृतम्। अग्रे पुनः लिखति न च नैव युक्त न्यायस्य अनित्यत्वज्ञापनार्थं तदिति। अत्र कश्चित् जिज्ञासते, अयि भो अत्र सूत्रे एवं न वक्तव्यं यत् सादृश्य पर्युदासबलेन यत् सादृश्यं गृह्यते तत्तु नैव युक्तमन्य सादृशाधिकरणे इति परिभाषया गृह्यते। सा परिभाषा अनित्या अस्ति, अतः कदाचित् सादृश्यं ग्रहीतुं न शक्येत। तेन धातुभिन्ना धातुसदृशा इति अर्थः कदाचित् न लभ्येत। अतः अत्र अर्थवद्ग्रहणं सार्थकम् अस्ति। तत् विषये उच्यते यद् नहि एवं नास्ति। तस्याः परिभाषायाः अनित्यत्वं भाष्यकारेण न स्वीकृतम्। अतः अर्थवद्ग्रहणेन तस्याः परिभाषायाः अनित्यत्वं ज्ञाप्यते इति वक्तुं न शक्यते इति। तदेव तत्र लिखितं तद् अनित्यत्वज्ञापने भाष्यसम्मत दृढतरफलाभावात्। भाष्यकारस्य दृढतरा काचित् सम्मतिः नास्ति। न च तादृशं किमपि विशिष्टं फलं भाष्यकारेण प्रोक्तम्। अतः भवता एवं न वक्तव्यं यत् परिभाषायाः अनित्यत्वात् कदाचित् सादृश्यरूपः अर्थः ग्रहीतुं न शक्येत। तदर्थम् अर्थवद्ग्रहणं कृतं वर्तते। किञ्च आहन् काण्डे इत्यादौ एतत् साध्यविभक्त्यनपेक्षत्वे तदित् इतर अनपेक्षत्वम् अस्त्येवेति तत्परिदासः सार्थकः अस्ति। यथा अहन् अस्ति, अहन् इत्यत्र नकारस्य लोपः भवितुमर्हति। यतोहि यदि सूत्रे धातुग्रहणं न स्यात् तदा धातोरपि प्रातिपदिक संज्ञा स्यात्। धातोः यदि प्रातिपदिक संज्ञा स्यात् तदा यदा अहन् धातु लङ् लकारे अट् आगमः क्रियते एवं च प्रथम पुरुषस्य एकवचने यदा
तिप् विभक्ति आनीयते एवं अनुबंध लोपे जाते तत्र इतश्च इति सूत्रेण इकारस्य लोपे जाते हलन्त्याभ्यो दीर्घात् सुतिस्य प्रत्यङ् हल् इति सूत्रेण तकारस्य लोपे जाते अहन् इत्यस्य धातुत्वात् तदा धातोरपि प्रातिपदिकसंज्ञकत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य कदाचित् लोपः स्यात् किंच अत्र अहन् इत्यत्र प्रातिपदिक संज्ञा फलभूत विभक्ति सुख तद भिन्न तिन समभिव्याहारेणैव अर्थबोधः जायते अतः एतस्यापि प्रातिपदिक संज्ञा भवितुमर्हति तद्धि धातु पर्युदासेन अत्र प्रातिपदिक संज्ञा वर्जते इति एवं काण्डे अत्र काण्डे इति प्रत्यांतं वर्तते तत्र यदि प्रत्यांतग्रहणं न स्यात् तदा धातु प्रत्यय अर्थवत्वाच्च तत्र विभक्तितर समभिव्याहारस्य अनपेक्षैव अर्थबोधकता स्यात् तेन अत्र प्रातिपदिक संज्ञा भवितुमर्हति सत्यांच प्रातिपदिक संज्ञायां ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण अत्र काण्डे इति एकारस्य ह्रस्वापत्तिः स्यात् तथा मास्तु एतदर्थं प्रत्यन्तपर्युदासोऽपि आवश्यकः वर्तते एतञ्च अहन् इत्यत्र नकारस्य लोपो मा भूत् एतदर्थं सूत्रे धातोः पर्युदासः आवश्यकः किंच काण्डे इत्यत्र ह्रस्वस्य आपत्तिवारणाय प्रत्यन्तस्य पर्युदासः अप्यावश्यकः अस्ति तदेव लिखितम् इत्यादौ एतस्य विभक्त्यनपेक्षत्वेऽपि अहन् इत्यत्र पदसाधनाय तिङ् विभक्ति भवति तत् इतरः सुविभक्तेः अत्र अपेक्षा नास्ति अतः प्रातिपदिक संज्ञा फलभूत विभक्तितर भिन्नस्य अपेक्षत्वेऽपि अनपेक्षत्वेऽपि तद् इतर अनपेक्षत्वम् अस्त्येव अर्थात प्रातिपदिक संज्ञा फलभूत विभक्ति अपेक्षा नास्ति इतर विभक्तेस्तु अपेक्षा वर्तते एव अतः तस्य पर्युदासस्य सार्थकता भवति यदि धातोः पर्युदासः न क्रियेत तदा न लोपस्य आपत्तिः एवं च यदि प्रत्यन्तस्य पर्युदासः न क्रियेत तदा काण्डे इत्यस्य ह्रस्वस्यापि आपत्तिः स्यात् न तत् केवल प्रत्ययस्य इति यदि केवलं प्रत्ययः स्यात् तदा अस्य प्रत्ययत्वं नास्ति प्रत्यान्तता अस्ति तेन प्रातिपदिक संज्ञायाः अत्र वारणं भवितुं नार्हति प्रत्यांतं विना तदुक्तं संख्याया अतिसदन्ताया हि सूत्रे भाष्ये न हि लोके केवले प्रत्ययनार्थो गम्यते केन तर्हि सप्रकृतिकेन इति संख्याया अतिसदन्ताया कन् इति सूत्रे भाष्ये भाष्यकारेण उक्तं यत् न हि लोके केवलेन प्रत्ययेन अर्थो गम्यते लोके हि केवलस्य प्रत्ययस्य अर्थो न भवति केवलेन प्रत्ययेन लोके अर्थः न बुध्यते किन्तर्हि सप्रकृतिकेन अर्थात प्रकृत्या सह यदि प्रत्ययः भवति तदा एव लोके अर्थबोधः जायते इति अतः कृतमात्रस्य तद्धितमात्रस्य शास्त्रीय अर्थवत्व सत्वपि लोक प्रसिद्धत्वम् अर्थवत्वं नास्ति इति अतएव भर्तृहरिणा अपि स्वकीये वाक्यपदीये उक्तं धात्वानां विशुद्धानां लौकिकोऽर्थो न विद्यते कृतद्धितानाम् अर्थश्च केवलानाम् अलौकिकः प्राग्विभक्तेस्तदन्तस्य तस्यैवार्थो न विद्यते इति अस्य अयमाशयः धात्वादीनां विशुद्धानाम् अर्थात यह विशुद्धो धातुः
अथवा यः विशुद्धः प्रत्ययः तस्य लौकिको अर्थो न विद्यते। शास्त्रीयः अर्थः सन्नपि लौकिकः अर्थः तस्य न भवति इति कृतद्धितानाम् अर्थस्य केवलानाम् अलौकिकः। कृत प्रत्ययस्य तद्धित प्रत्ययस्य केवलस्य यः अर्थः भवति स अलौकिकः अर्थः अस्ति। लोक बुद्धः अर्थः नास्ति, लोकेन बोध्य अर्थः नास्ति इति प्राग् विभक्ते प्राक् केवलस्य प्रकृतेः अपि न प्रयोगः तदन्तस्य। एवं केवल यदि प्रयोगः क्रियते तदा तदन्तस्यैव अर्थात् प्रकृतिपूर्व प्रत्यान्तस्यैव प्रयोगः क्रियते। विभक्ते प्राक् केवलस्य प्रकृते प्रयोगः तथैव अर्थो न विद्यते। यदि प्रयोगः क्रियते चेत् तदा तस्य लौकिकः अर्थः न भवति, लोके कश्चन विशिष्ट अर्थः न बुध्यते इति। अतएव पदसंज्ञा सूत्रे अंतःग्रहणं संज्ञाविधौ तदन्त विद्यभाव ज्ञापकत्वे कृतद्धिति सूत्रे अंतःग्रहणं कर्तव्यं न कर्तव्यम् अर्थवदिति वर्तते। कृतद्धितान्तं चैवार्थवत् न केवलः कृतस्तद्धिता वा इति भाष्यम् उपादाय शास्त्रीयार्थग्रहणे अर्थवद् ग्रहणानुवृत्तिर्वैयर्थ्येन तदनुवृत्ति सामर्थ्यात् लौकिकार्थ प्रत्यासन्नो अभिव्यक्ततरो यो अर्थः प्रत्यांतेषु लक्ष्यते स आश्रियते इति